हरि ओं श्रीगुरुभ्यो नमः। श्री सीतालक्ष्मणभरतशत्रुघ्नसमेत श्रीरामचन्द्रस्वामिने नमः। श्रीमद्वाल्मीकिरामायणं सुन्दरकाण्डम् अष्टादश सर्गः रावणागमनं। तदा विप्रेक्षमाणस्य वनं पुष्पितपादवं विचिन्नदश्च वैदेहीं किञ्चिच्छेषा निशाभवत् षडङ्गवेदविदुषां क्रतुप्रवरयाचिनां शुश्रावा ब्रह्मघोषांश्च विरात्रे ब्रह्मरक्षसाम् अधमङ्गलवादित्रे शब्दे श्रोत्रमनोहरेः प्रावोद्यतमहाबाहुर्दशग्रीवो महाबलः विबुध्यतो यथा कालं राक्षसेन्द्राप्रतापवान् सस्तमाल्याम्बरधरो वैदेहीमन्वचिन्तयन् वृषं नियुक्तस्तस्यां च मदनेन मदोत्कटः न सदं राक्षसकामं शशाकात्मनिगूहितम् स सर्वाभरणैर्युक्तो बिभ्रच्चियमनोत्तमां तां नगैर्विविधैर्जुष्टां सर्वपुष्पफलोगमैः वृदां पुष्करिणीभिश्च नानापुष्पोपशोभितां सदा मदैश्च विहगैः विचित्रां परमाद्भुतैः ईहामृगैश्च विविधैर्वृदां दृष्टिमनोहरैः वीथी सम्प्रेक्षमाणश्च मणिकाञ्चनतोरणाः नानामृगगणाकीर्णं फलैः प्रापदितैर्वृदाम् अशोकवनिकामेव प्राविशत् सन्ददद्रुमाम् अङ्गनाशतमात्रं दो तं व्रजन्दमनुव्रजद महेन्द्रमिव पौलस्त्यं देवगन्धर्वयोषितः दीपिका काञ्चनी काश्चित् जघ्रोस्तत्र योषितः वाणव्यजनहस्ताश्च तालवृन्दानि चापराः काञ्चनैरपि भृङ्गारैः जह्रो सलिलमग्रतः मण्डलाग्रान् वृषीं चैव गृह्यान्या पृष्ठतो ययुः काचित् रत्नमयीं पात्रीं पूर्णां पानस्य भामिनी दक्षिणेनैव तदा जग्राहवाणिना राजहंसप्रतीकाशं छत्रं पूर्णशशिप्रभं सौवर्णदण्डमपरा गृहीत्वा पृष्ठतो ययो निद्रामदपरीताक्ष्यो रावणस्योत्तमास्त्रियः अनुजग्मोपदिं वीरं घनं विद्युल्लता इव व्याविद्धहारकेयूराः समामृदितवर्णकाः समागलितकेशान्ताः सस्वेदवदनास्तथा घूर्णन्त्यो मदशेषेण निद्रया च शुभाननाः श्वेतकृष्टाङ्गकुसुमाः सुमाल्याकुलमुद्धजाः प्रयान्तं नैरृतपदिं नार्यो मदिरलोचनाः बहुमानाच्च कामाच्च प्रिया भार्यास्तमन्युः स च कामपराधीनः पदिस्तासा महाबलः सीतासक्तमनामन्दो मदाञ्चित गतिर्बभूं ततः काञ्चीनिनादं च नूपुराणं च निःस्वनं शुश्रावा परमस्तेनां स कविर्मारुतात्मजः तं चाप्रतिमकर्माणाम् अचिन्त्यबलपौरुषं द्वारदेशमनुप्राप्तं ददर्श हनुमन् कविः दीपिकाभिरनेकाभिः समन्दादवभासितं गन्धतैलावसिक्ताभिर्धीयमाणाभिरग्रतः कामदर्पमदैर्युक्तं जिग्मताम्रायते क्षणं समाक्षमिव कन्दर्पम् अपविद्धशरासनं मथितामृतफेनाभमरजो वस्त्रमुत्तमं सलीलमनुकर्षन्दं विमुक्तं सक्तमङ्गदे तं पत्रविडमेलीनः पत्रपुष्पघनावृतः समीपमुपसंक्रान्तं निध्यातुमुपचक्रमे अवेक्षमाणस्तु ततो ददर्श कविकुञ्चरः रूपयौवनसम्पन्ना
रावणस्य वरस्त्रियः ताभिः परिवृतो राजा सुरूपाभिर्महाशयाः मृगद्विजसङ्कुष्टं प्रविष्टा प्रमदावनं क्षीपो विचित्राभरणा शङ्कुकर्णो महाबलः तेन विश्रवसपुत्रः स दृष्टो राक्षसादिवः मृद परमनारीभिः ताराभिरिव चन्द्राः तं ददर्श महातेजाः तेजोवन्तं महाकविः रावणोऽयं महाबाहुरिति सञ्चिन्त्य वानरः सोऽयमेव पुराशेदे पुरमध्ये गृहोत्तमे अवप्लुतो महातेजा हनुमान् मारुतात्मजः स तदाप्युग्रतेजासन् निर्धोदस्तस्य तेजसा पत्रगुह्यान्तरे सक्तो हनुमान् संवृतोऽभवत् स तामसितकेशान्तां शुश्रोणीं संहतस्तनीं दुदृक्षुरसितापाङ्गम् उपवार्तत रावणः। इति श्रीमद् रामायणे सुन्दरकाण्डे 18 सर्गः। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। सर्वं श्रीकृष्णार्पणमस्तु।